ओम उद्दीपस्वदा भवेद वक्ष्मणेर्ते मम वशगं यमह्यमावह जीवनं च दिह दिह दीपाराधनमुहूर्तः साकारं व्याप्तं येन शिराशर तत्पदन्दलिहनञ्जोगं तस्मै श्रीगुरवे नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं वाटिకి కొద్దిగా నూనె రాయండి आनन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवोपास्महे सात्यन्त्रिवर्ति संयुक्तमनिहिना योजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यनिविरावः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने राहिमान्नरकाद्घोरा दिव्यज्योतिर्नमोऽस्तुते श्रीमन्नः दीपाधिष्ठानदेवतायै नमः अखण्डदीपप्रज्वलनमुहूर्तः शुभमुहूर्तोऽस्तु वाङ्केशवाय स्वाहा श्रीमहाविश्वकर्माग्नया समर्थमानस्याद्य ब्रह्मणः द्वितीयपरार्धे कश्यप ब्रह्म कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे शम्भुद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णा गोदावर्योः मध्यप्रदेशे यजमानस्य श्रीमन्महाबाला त्रिपुरसुन्दरदेवतामुखमण्डपसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन स्वस्ति श्रीप्रभवादिषष्ठी संवत्सरे माङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते मङ्गलं गौधरेन्द्राय महनीय गुणात्मने चक्रवर्तितनोजाय सार्वभौमाय मङ्गलम् श्री बाला त्रिपुरसुन्दरदेवतायै नमो नमः सिद्धेः आनन्दकर्पूरदिव्यमङ्गल नीराजनम् अवधारयामि पापात्मा पापसम्भवः राहिमां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी।